ॐ श्री गुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। शरीरं स्वरूपं तथा वाक्कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवं सर्वमेतादिजातं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। षडङ्गादिवेदो मुखे सश्रविद्य कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मातो न चान्य मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दम् मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। यशो मे गतं भिक्षुदानप्रताप जगत्पातु सर्वं करेयं प्रसादः मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। योगेन वा वाजिराजो न कान्ता सुखेनैव वित्तेषु चित्तम् मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्ये वसास्य गेहेन कार्ये न देहे मनो वर्तते मद्वनाख्ये मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदे यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् इति श्रीशङ्कराचार्यविरचित गुरु अष्टकं सम्पूर्णम्। ॐ श्री गुरुभ्यो नमः।
ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः।